ॐ श्री दुर्गायै नमः। अध श्री दुर्गा सप्तशती प्रथमोऽध्याय विनियोग। अस्य श्री प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्द नन्दाशक्ति रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेद स्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोग ज्ञानम्। ॐ खड्गं चक्रगदेषु चापपरिगान् शूलं भुसुण्डीं शिरशङ्खं सन्ददतीं करस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मज्जुतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुः कज्जतेष्टमां निशामय तदुत्पत्तिं विस्तराद्गदतो मम महामायानुभावेन यदा मन्वन्तराधिप स बभूव महाभाग सावर्णिस्तनयो रवे स्वारोचिषेन्तरे पूर्वं चैत्रवंशसमुद्भव सुरदो नाम राजा भूसमस्ते क्षितिमण्डले तस्य पालयत सम्यक् प्रजा पुत्रानि वौरसान् बभूवुः शत्रवो भूपाः कोलाविध्वंसिनस्तदा तस्य तैरभवद् युद्धमतिप्रबलदण्डिन न्यूनैरपि सा तैर्युद्धे कोलाविध्वंसिभिर्जित ततौ स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तौ सा महाभागस्तैस्तदा प्रबलारिभिः अमयचैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततो मृगया व्याजेन हृतस्वाम्यः स भूपति एकाकी हयमारुह्य जगाम गहनं वनं स तत्राश्रममद्राक्षी द्विजवर्यस्य मेधस प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थौ कञ्चित्सकालं च मुनिना तेन सत्कृत इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनम् मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्यैर्धर्मता पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मद मम वैरिवशं यात कान् भोगानुपलस्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्ति
भक्तिं ध्रुवं त्यज्य कुर्वञ्चन्यमहीभृताम् असम्यग्वयशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चितः सोऽति दुःखेन क्षयं कोऽसो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिव तत्र विप्राश्रममभ्यासे वैश्यमेकं ददर्श स पृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच स तं वैश्य प्रश्रयावनतो नृपं वैश्य उवाच समाधिर्नाम वैश्यो हमुत्पन्नोऽतनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थिता किं नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतं कदन्ते किं नु सद्वृत्तां दुर्वृत्ताः किं नु मे सुताः राजोवाच यैर्निरस्तो भवान् लुब्धै पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसं वैश्य उवाच एवमेतज्जदा प्राह भवानस्मद्गतं वच किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सञ्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृत पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनस्तेष्वा प्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमा कृत्वा तु तौ यदा न्यायं यदार्हं तेन संविदम् उपविष्टौ कदा काश्चिच्चक्रतुर्वैश्य पार्थिवौ राजोवाच भगवं स्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसा स्वचित्तायत्ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यदाग्नस्य किमेतन्मुनिसत्तमाम् अयं च निकृत पुत्रैर्दारैर्भृत्यै
तदोज्झिता स्वजनेन च सन्त्यक्तस्तेषु हार्दि तदाप्यति एवमेष तदाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मनुत्वाकृष्टमानसौ तत्किमेतन्महाभागा यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकानन्दस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागा याति चैवं पृथक् पृथक् दिवान्दाः प्राणिनः केचिद्रात्रान्वन्दास्तदा परे केचिद्दिवा तदा रात्रौ प्राणिनस्तुल्यदृष्टय ज्ञानिनो मनुजा सत्यं किं तु ते न हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादय ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तदोभयो ज्ञानेऽपि सति पश्यैतान् पतङ्गान् चावचञ्चुषु कणमोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्रा साभिलाषा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तदापि ममतावत्ते मोहगत्ते निपातिता महामाया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पते महामाया हरिश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलदाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं ध्वजां यत्प्रभावा च सा देवी यस्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वरां ऋषिरुवाच निश्चैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तदापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगच्चेकार्णवीकृते आस्तीर्यशेषमभजत् कल्पान्ते भगवान् प्रभु
तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्मानमुज्यतौ स नाभिकमले विष्णो स्थितो ब्रह्मा प्रजापति दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनादाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभु ब्रह्मोवाचां त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कार स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव संज्ञा सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत् सृज्यते जगत् त्वयैतत् पाल्यते देवी त्वमस्यन्त्ये च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तदा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनीं कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणां त्वं स्त्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तदा तुष्टिस्त्वं शान्ति क्षान्तिरेव चां खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तदा शङ्किनी चापिनी बाणभुसुण्डी परिगायुधा सौम्या सौम्यतरा शेषसौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वा किलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पाच्यति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वर विष्णु शरीरग्रहणमहमीशान एव चां कारितास्ते यतो तस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावै स्वैरुदारैर्देवी संस्तुता मोहयैतौ दुरादर्शा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु
हृदयेभ्यस्तदोरसा निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मन उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दन ये कार्णवे हि शयनात्तत स ददृशे च तौ मधुकैटभौ दुरात्मानावतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोज्जमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरि पञ्चवर्षसहस्राणि बाहुप्रहरणो विभु तावप्यति बलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोस्मत्तो व्रियतामिति केशवं श्रीभगवानुवाच भवते मज्जमे तुष्टौ मम वज्रापुभावपि किमन्येन वरेणात्र एतावद्विवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षण आवां जहि न यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तदेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयो एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः।